कदापि जन्मर्क्षदिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुरा महानसस्त्वां सविधे निधाय सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालकप्रभीतिसङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्राविभवत्समीपतः परिस्फुटद्दारुचटच्चटारवः ततस्तदा कर्णनसम्भ्रमश्रमं प्रकम्पिवक्षोजभराव्रजाङ्गनाः भवन्तमन्तर्ददृशुः समन्ततो विनिष्पतद्दारुणदारुमध्यगं शिशोरहो किमभूदिति धृतं प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलार्द्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयो विसङ्कटं यच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिकादत्तकरास्त्वदीक्षकाः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीशते पालकबालका जगुः भिया तदा किञ्चिदजानतामिदं कुमारकाणामतिदुर्घटं वचः भवत्प्रभावा विधुरैरितीरितं मनागिवाशङ्क्यत दृष्टपोतनैः प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौनुकरौ विरोचितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशुरङ्गनाजनाः अये सुतं देहि जगत्पते कृपातरङ्गपातात् परिपातमद्य मे इति स्म सङ्गृह्य पिता त्वदङ्गकं मुहुर्मुहुः श्लिष्यति जातकण्टकः अनो निलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवं प्रपूजितैस्तत्र ततो द्विजातिभिः विशेषतो लम्भितमङ्गलाशिषः व्रजन्निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।